चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजाऋषेज प्रवरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय श्रीरामचन्द्रस्वामिने साक्षात् महाविष्णुस्वरूपाय कन्यार्थिने वराय सीतादेवी प्रवरम् चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। आङ्गीरसायास्य गौतमत्रया ऋषेज प्रवरान्वित गौतमसगोत्रोद्भवस्य गौतमसगोत्रोद्भवे स्वर्णरोम महाराजवर्मणो नप्त्रे चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। आङ्गीरसायास्य गौतमत्रया ऋषेज प्रवरान्वित गौतमसगोत्रोद्भवस्य गौतमसगोत्रोद्भवे।